अब ब्राह्म मुहूर्त हो गया है। चिड़ियां चहचहाने लगी हैं। पक्षी मधुर स्वर में ईश्वर का गुणगान कर रहे हैं। हमें भी इस पवित्र वेला में ईश्वर का ध्यान करना चाहिए। परम पिता परमेश्वर ने हमें समस्त सुख सुविधाओं से संपन्न यह मानव जीवन प्रदान किया है। अतः हमें प्रातः व सायं मन, वचन व कर्म से पवित्र होकर संध्योपासना करनी चाहिए। वैदिक संध्या। अथ वैदिक संध्या। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हे प्राण स्वरूप, दुख विनाशक, स्वयं सुख स्वरूप और सुखों के देने हारे प्रभु, हम आपके वर्णीय तेज स्वरूप का ध्यान करते हैं। आप कृपा करके हमारी बुद्धियों को सन्मार्ग में प्रेरित कीजिए। अब निम्न मंत्र से दाएं हाथ में जल लेकर 3 बार आचमन करें। ॐ शन्नो देवीरभिष्टाय आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः। बाएं हाथ में जल लेकर दाएं हाथ की अनामिका व मध्यमा अंगुलियों से इंद्रिय स्पर्श करें। ऐसा करते समय ईश्वर से इंद्रियों में बल व ओज की प्रार्थना करनी चाहिए। ॐ वाक् वाक्, ॐ प्राणः प्राणः, ॐ चक्षुश्चक्षुः, ॐ श्रोत्रं श्रोत्रम्, ॐ नाभिः, ॐ हृदयम्, ॐ कण्ठः, ॐ शिरः, ॐ बाहुभ्यां यशो बलम्, ॐ करतलकरपृष्ठे, ॐ भूः पुनातु शिरसि, ॐ भुवः पुनातु नेत्रयोः, ॐ स्वः पुनातु कण्ठे, ॐ मः पुनातु हृदये, ॐ जनः पुनातु नाभ्याम्, ॐ तपः पुनातु पादयोः, ॐ सत्यं पुनातु पुनः शिरसि, ॐ खं ब्रह्म पुनातु सर्वत्र। इस मंत्र से 3 प्राणायाम करें। ॐ भूः, ॐ भुवः, ॐ स्वः, ॐ मः, ॐ जनः, ॐ तपः, ॐ सत्यम्, ॐ ऋतं च सत्यं चाभिधात्तपसोऽध्यजायत ततो रात्र्यजायत ततः समुद्रो अर्णवः, ॐ समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशि, ॐ सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वः। हे ईश्वर, इस संसार में जितने भी ऋतु व सत्य पदार्थ हैं, सब आपके बनाए हुए हैं। आप ही सूर्य चंद्र आदि नक्षत्रों को अनादि काल से बनाकर धारण कर रहे हैं। इस मंत्र से पुनः 3 आचमन करें। ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। ॐ प्राचीदिगग्निरधिपतिरसितो रक्षितादित्या इषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। ॐ दक्षिणादिगिन्द्रोऽधिपतिस्थिरश्चिराजी रक्षिता पितर इषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। ॐ प्रतीचीदिग्वरुणोऽधिपतिः प्रीदाकु रक्षितान्नविषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। ॐ उदीचीदिक्सोमोऽधिपतिः स्वजो रक्षिता शनिरिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। ॐ ध्रुवादिग्विष्णुरधिपतिः कल्माषग्रीवो रक्षिता वीरुध इषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। ॐ ऊर्ध्वादिग्बृहस्पतिरधिपतिः श्वित्रो रक्षिता वर्षमिषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नम इषुभ्यो नम एभ्यो अस्तु। योऽस्मान् द्वेष्टियं वयं द्विष्मस्तं वोजं भेदद्मः। हे पावन परमेश्वर, आप प्राची प्रतीची आदि समस्त दिशाओं में विद्यमान होकर हम सब की रक्षा करते हैं। हम आपके रक्षक स्वरूप को बार बार प्रणाम करते हैं तथा द्वेष भाव को आपकी न्याय व्यवस्था में समर्पित करते हैं। ॐ उद्वयं तमसस्परिस्वः पश्यन्त उत्तरम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम्। ॐ उदुत्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम्। ॐ चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्निः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्च स्वाहा। ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं। प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतम् भूयस्य शरदः शतात्। हे पिता, आपकी दया से हम अज्ञान अंधकार से ज्ञान व प्रकाश की ओर बढ़ें तथा समस्त इंद्रियों से भद्र आचरण करते हुए तथा आपका स्मरण करते हुए 100 वर्ष तक सुखपूर्वक जीवन यापन करें। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हे प्राण स्वरूप, दुख विनाशक, स्वयं सुख स्वरूप और सुखों के देने हारे प्रभु, हम आपके वर्णीय तेज स्वरूप का ध्यान करते हैं। आप कृपा करके हमारी बुद्धियों को सन्मार्ग में प्रेरित कीजिए। हे ईश्वर दयानिधे, भवत्कृपयानेन जपोपासनादि कर्मणा धर्मार्थ काम मोक्षाणां सद्य सिद्धिर्भवेन्नः। हे दयानिधान, हम आपकी उपासना करते हैं। आप कृपा करके हमें शीघ्र धर्म, अर्थ, काम और मोक्ष की प्राप्ति कराइए। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम शांति शांति शांति। हे सुख स्वरूप व सुख प्रदाता, कल्याण कारक, मंगल स्वरूप, मोक्ष के देने हारे पूज्य प्रभु, हम पुनः पुनः आपके शिवरूप को प्रणाम करते हैं। महर्षि दयानंद सरस्वती ने संध्या के पश्चात यज्ञ को बहुत महत्व दिया है। इसलिए सुख व ऐश्वर्य की कामना करने वाले प्रत्येक सदगृहस्थ को प्रतिदिन दैनिक यज्ञ अवश्य करना चाहिए। यज्ञ से पूर्व सत्य आचरण का व्रत लेकर संकल्प ग्रहण करें। पश्चात यज्ञोपवीत धारण कर निम्न विधि से यज्ञ प्रारंभ करें। इन मंत्रों से 3 बार आचमन कर अंग स्पर्श करें। ओम अमृतोपस्तरणमसि स्वाहा। ओम अमृतापिधानमसि स्वाहा। ओम सत्यं यशः श्रीर्मयि श्रीश्रयतां स्वाहा। ॐ वाङ्मासेषु ॐ नसोर्मे प्राणोऽस्तु ॐ अक्षणोर्मे चक्षुरस्तु ॐ कर्णयोर्मे श्रोत्रमस्तु ॐ बाहोर्मे बलमस्तु ॐ उर्वोर्म ओजोऽस्तु ॐ अरिष्टानि मेऽङ्गानि तनुस्तन्वा मे सहसन्तु। अथेश्वर स्तुति प्रार्थनोपासना मन्त्राः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। तु सर्वेश सकल सुखदाता शुद्ध स्वरूप विधाता है, उसके कष्ट नष्ट हो जाते जो तेरे ढिंग आता है। सारे दुर्गुण दुर्व्यसनों से हमको नाथ बचा लीजे, मंगलमय गुण कर्म पदार्थ प्रेम सिंधु हमको दीजे। ओम हिरण्यगर्भ समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। स सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। तू ही स्वयं प्रकाश सुचेतन सुख स्वरूप शुभ त्राता है। सूर्य चंद्र लोकादिक को तू रचता और टिकाता है। पहले था अब भी तू ही है, घट घट में व्यापक स्वामी। योग भक्ति तप द्वारा तुझको पावे हम अंतर्यामी। ओम य आत्मदा बलदा यस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। तू ही आत्मज्ञान बलदाता सुयश विद्य जन गाते हैं। तेरी चरण शरण में आकर भव सागर तर जाते हैं। तुझको ही जपना जीवन है, मरण तुझे बिसराने में। मेरी सारी शक्ति लगे प्रभु तुझसे लगन लगाने में। ओम यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। तूने अपनी अनुपम माया से जग में ज्योति जगाई है। मनुज और पशुओं को रचकर निज महिमा प्रगटाई है। अपने ही सिंहासन पर श्रद्धा से तुझे बिठाते हैं। भक्ति भाव की भेंटें लेकर तव चरणों में आते हैं। ओम ये नद्यौरुग्रा पृथिवी च दृढा येन स्वस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। तारे रविचंद्रादिक रच कर निज प्रकाश चमकाया है। धरणी को धारण कर तूने कौशल अलख लखाया है। तू ही विश्व विधाता पोषक, तेरा ही हम ध्यान धरे। शुद्ध भाव से भगवन तेरे भजनामृत का पान करे। ॐ प्रजापतेन त्वदेतान्यो विश्वा जातानि परिता बभूव। यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीणाम्। तुझसे भिन्न न कोई जग में, सब में तू ही समाया है। जड़ चेतन सब तेरी रचना, तुझ में आश्रय पाया है। हे सर्वोपरि विभो विश्व का तूने साज सजाया है। हेतु रहित अनुराग दीजिए, यही भक्त को भाया है। ॐ स नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा। यत्र देवा अमृतमानशानास्तृतीये धामन्नध्यैरयन्त। तू गुरु है, प्रजेश वितु है, पाप पुण्य फलदाता है। तू ही सखा मम बंधु, तू ही तुझसे ही सब नाता है। भक्तों को इस भव बंधन से तू ही मुक्त कराता है। तू है अजय द्वैत महाप्रभु, सर्व काल का ज्ञाता है। ॐ अग्नेनाय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान्। यूयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। तू है स्वयं प्रकाश रूप प्रभु सबका सिरजनहार तू ही, रसना निश दिन रटे तुम्ही को मन में बसना सदा तुही। अग अनर्थ से हमें बचाते रहना हरदम दया निधान, अपने भक्त जनों को भगवान दीजे यही विशद वरदान। इति ईश्वर स्तुति प्रार्थनोपासना प्रकरणम। निम्न मंत्रों से यजमान यज्ञ कुंड में अग्न्याधान करे। ओम भूर्भुवः स्वः, ओम भूर्भुवः स्वर्द्यौरिव भूम्ना पृथिवी वरिम्णा तस्यास्ते पृथिवी देवयजनी पृष्ठेऽग्निमन्नादमन्नाद्यायादधे। ॐ उद्बुध्य स्वाग्ने प्रतिजागृहे त्वमिष्टापूर्ते संसृजेथामयञ्च अस्मिन् सदस्ते अध्युत्तरस्मिन् विश्वे देवा यजमानस्य सीदत। 3 समिधाएं घृत में डुबो लें। पश्चात प्रथम मंत्र से एक, द्वितीय व तृतीय मंत्र से दूसरी तथा चतुर्थ मंत्र से तीसरी समिधा यज्ञ कुंड में रखें। ॐ अयन्त इत्मात्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ समिधाग्निं ध्रुवस्य तद्घृतैर्बोधयतातिथिम् आस्मिन् हव्या जुहोतन स्वाहा। इदमग्नये मम। ॐ सुसमिद्धाय शोचिषेघृतं तीव्रं जुहोतन अग्नये जातवेदसे स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ तन्त्वा समिद्भिरङ्गिरोघृतेन वर्धयामसि बृहच्चोचाय विष्ठ्य स्वाहा। इदमग्नये अङ्गिरसेदन्न मम। अब निम्न मंत्र से 5 घृत की आहुतियां दी। ॐ अयन्त इद्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ अयन्त इद्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ अयन्त इद्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ अयन्त इद्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। ॐ अयन्त इद्म आत्मा जातवेदस्तेनेभ्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। इदमग्नये जातवेदसेदन्न मम। निम्न मंत्रों से जल सिंचन करें। पूर्व दिशा में। ॐ अदितेऽनुमन्यस्व। पश्चिम दिशा में ॐ अनुमतेऽनुमन्यस्व। उत्तर दिशा में ॐ सरस्वत्यनुमन्यस्व। अब दक्षिण दिशा से लेकर वेदी के चारों ओर ॐ देव सवितः प्रसुव यज्ञं प्रसुव यज्ञपतिं भगाय दिव्यो गन्धर्वः केतपुः केतन्नः पुनातु वाचस्पतिर्वाचं नः स्वदतु। निम्न मंत्रों से घृत की आहुतियां दी। उत्तर भाग अग्नि में ॐ अग्नये स्वाहा इदमग्नये मम। दक्षिण भाग अग्नि में ॐ सोमाय स्वाहा इदं सोमाय इदं मम। तृतीय व चतुर्थ मंत्र के पश्चात यज्ञ कुंड के मध्यम भाग में आहुति दें। ॐ प्रजापतये स्वाहा इदं प्रजापतये इदं मम। ॐ इन्द्राय स्वाहा इदमिन्द्राय इदं मम। इन मंत्रों से घृत की आहुतियां दें। ॐ भूरग्नये स्वाहा इदमग्नये इदं मम। ॐ भुवर्वायवे स्वाहा इदं वायवे इदं मम। ॐ स्वरादित्याय स्वाहा इदमादित्याय इदं मम। ॐ भूर्भुवः स्वरग्निवायवादित्येभ्यः स्वाहा इदमग्निवायवादित्येभ्य इदं मम। इस मंत्र से भात अथवा घृत की आहुति दी। ॐ यदस्य कर्मणोऽत्यरीचं यद्वान्यूनमिहाकरम् अग्निष्टस्विष्टकृद्विद्यात् सर्वं स्विष्टं सुहुतं करोतु मे। अग्नये स्विष्टकृते सुहुतहुते सर्वप्रायश्चित्ताहुतीनां कामानां समर्धयित्रे सर्वान्नः कामान् समर्धय स्वाहा। इदमग्नये स्विष्टकृते इदं मम। इस मंत्र से मौन रहकर एक घृत की आहुति दी। ॐ स्वाहा इदं प्रजापतये इदं मम। अब विशेष यज्ञ के लिए 12 मंत्र बताए जाते हैं। प्रथम 4 मंत्रों से घृत की तथा शेष मंत्रों से घृत व सामग्री की आहुतियां दें। ॐ भूर्भुवः स्वः अग्न आयुंषि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छूनां स्वाहा इदमग्नये पवमानाय इदं मम। ॐ भूर्भुवः स्वः अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयं स्वाहा इदमग्नये पवमानाय इदं मम। ॐ भूर्भुवः स्वः अग्ने पवस्व स्वपास्मे वर्चः सुवीर्यं दधद्रयिं मयि पोषं स्वाहा इदमग्नये पवमानाय इदं मम। ॐ भूर्भुवः स्वः प्रजापतेन त्वदेतान्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीणां स्वाहा इदं प्रजापतये इदं मम। ॐ त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेरो अवयासि शिष्ठः यजिष्ठो वह्नितमः शोशुचानो विश्वाद्वेषांसि प्रमुमुग्ध्यस्मा स्वाहा इदमग्निवरुणाभ्यामिदं मम। ॐ स त्वन्नो अग्ने वमो भवोति नेदिष्टो अस्या उषसो विष्टौ अवयक्ष्वनो वरुणं रराणो विमृडीकं सुहवो नयेधि स्वाहा। इदमग्निवरुणाभ्यामिदन्न मम। ॐ इमं मे वरुणश्रुधि हवमद्या च मृडय त्वामवस्युरा चके स्वाहा। इदं वरुणाय इदन्न मम। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ति यजमानो हविर्भिः अहीडमानो वरुणेह बोध्युरुशंसमान आयुः प्रमोषि स्वाहा। इदं वरुणाय इदन्न मम। ॐ एते शतं वरुणये सहस्रं यज्ञिया पाशा वितता महान्तः तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्य इदन्न मम। ॐ अयाश्चाग्नेयस्य न विषस्ति पाश्च सत्यमित्वमयासि अयानो यज्ञं वहास्य यानो देहि भेषजं स्वाहा। इदमग्नये मम। ॐ उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं श्रथाय अथा वयमादित्यव्रतीतवानागसु अरितैः स्याम स्वाहा। इदं वरुणायादित्यायादितये चैदन्न मम। ॐ भवतन्नः समनसौ सचेतसावरीपसौ मा यज्ञं हिंसिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यनः स्वाहा। इदं जातवेदोभ्यामिदन्न मम। दैनिक एवं विशेष यज्ञ की अंतिम आहुतियां एक समान ही होती हैं। अतः अब निम्न मंत्रों से घृत व सामग्री की आहुतियां दें। ॐ सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा। ॐ सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा। ॐ ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ॐ सजूर्देवेन सवित्रा सजूरुषसेन्द्रवत्या जुषाणः सूर्यो वेतु स्वाहा। ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। ॐ अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा। ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। ॐ सजूर्देवेन सवित्रा सजूरात्रीन्द्रवत्या जुषाणो अग्निर्वेतु स्वाहा। ॐ भूरग्नये प्राणाय स्वाहा। इदमग्नये प्राणाय इदन्न मम। ॐ भुवर्वायवे अपानाय स्वाहा। इदं वायवे अपानाय इदन्न मम। ॐ स्वरादित्याय व्यानाय स्वाहा। इदमादित्याय व्यानाय इदन्न मम। ॐ भूर्भुवः स्वरग्निवायवादित्येभ्यः प्राणापानव्यानेभ्यः स्वाहा। इदमग्निवायवादित्येभ्यः प्राणापानव्यानेभ्यः इदन्न मम। ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वरों स्वाहा। ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु स्वाहा। ॐ विश्वानि देव सवितदुरितानि परासुव यद्भद्रं तन्न आसुव स्वाहा। ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोधस्मज्जुहुराणमेनो भूयिष्ठान्तेन मुक्तिं विधेम स्वाहा। ॐ भूर्भुवः स्वः। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा।